इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी शनिवासरे जयपुरस्य राजस्थान अन्ताराष्ट्रिय केन्द्रे आरक्षि महानिदेशकानां महानिरीक्षकाणां च 23-2000 अखिल भारतीय सम्मेलने भागं भजिष्यति। भारत नेपाल देशाभ्यां विद्युत् क्षेत्रे निवेश क्षेत्रे च महत्वपूर्ण संधिद्वये हस्ताक्षराणि कृतानि। केन्द्रीय सहकारिता मंत्री अमित शाह अवोचत् यत् भारतं 27-2000 वर्षं यावत् द्विदल क्षेत्रे आत्मनिर्भरं भविष्यति। अपि च भारत दक्षिण अफ्रीका दलयोः क्रिकेट निकष श्रृंखलायाः द्वितीयान्तिमा स्पर्धा भारतेन विजिता। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अस्य जनवरी मासस्य 6-7 दिनाङ्कयोः जयपुरस्य राजस्थान अन्ताराष्ट्रिय केन्द्रे आरक्षि महानिदेशकानां महानिरीक्षकाणां च 23-2000 अखिल भारतीय सम्मेलने भागं भजिष्यति। त्रिदिवसीयं सम्मेलनं श्वः आरप्स्यते। सम्मेलनावधौ साइबर अपराधे, प्रौद्योगिक्याम्, आततायिनां विरुध्य समस्यासु, वामपन्थोग्रवादे, कारागृह संवर्धने, आरक्षि व्यवस्थायां च चर्चा भविष्यति। सम्मेलनस्य कार्यसूच्यां नूतनापराधिक विधीनां योजनाय रूपरेखासु अपि चर्चा सम्मिलितास्ति। आरक्षि सुरक्षा व्यवस्थयोः आर्टिफिशियल इंटेलिजेंस, डीप फेक इत्येतयोः नवप्रौद्योगिक्योः जनित समस्याभिः निदानाय च चर्चा करिष्यते। नेपाल भारत संयुक्तायोगस्य 7मोपवेशने भागग्रहणाय विदेशमन्त्रिणः एस जयशंकरस्य नेतृत्वे भारतीयं प्रतिनिधिमण्डलम् अद्य काठमाण्डूनगरं सम्प्राप्तम्। त्रिभुवन अन्ताराष्ट्रिय विमानस्थानकं सम्प्राप्य नेपालस्य विदेशमन्त्रिणा नारायण प्रसाद सौद इत्यनेन सर्वकारस्य वरिष्ठाधिकारिभिः साकं डॉक्टर जयशंकरस्य स्वागतं विहितम्। देशद्वयेन महत्वपूर्ण सन्धिद्वये हस्ताक्षराणि कृतानि। प्रथमा सन्धिः दीर्घकालिक विद्युत् सम्बद्धा अस्ति। द्वितीय सन्धौ च उच्च प्रभाव सामुदायिक विकास परियोजनासु निवेश संवर्धने साहमत्यं प्रकटितम्। इतः परं विदेशमन्त्री द्विपक्षीय सम्बन्धानां स्थितेः समीक्षां विधास्यति। सः नेपालस्य राष्ट्रपतिना रामचन्द्र पौडेलेन, प्रधानमन्त्री पुष्पकमलदहल इत्यनेन च साकं मेलनं करिष्यति। अपि च परस्परहितविषयेषु चर्चां करिष्यतः। संयुक्तायोगस्य उपवेशने उभौ विदेशमन्त्रिणौ संयुक्तरूपेण नेपाल भारतयोः सीमायां ट्रांसमिशन लाइन इत्येतेषाम् उद्घाटनं करिष्यतः। केन्द्रीय सहकारिता मंत्री अमित शाह अवोचत् यत् भारतं 27-2000 वर्षं यावत् द्विदल क्षेत्रे आत्मनिर्भरं भविष्यति। अमुनोक्तं यत् सम्प्रति भारतं मुद्गचकयोः क्षेत्रे आत्मनिर्भरं सञ्जातम्। परम् अद्यापि राष्ट्रम् अन्येषां द्विदल धान्यानाम् आयातं करोति। राजधान्यां नवदिल्ल्याम् अद्य तुवर द्विदलोत्पादकानां कृषकाणां पञ्जीकरण क्रय धन प्रदानाय च अन्तर्जाल पटलस्य लोकार्पणावसरे श्रीशाहेन इदं प्रोक्तम्। विगतेषु 9 वर्षेषु प्रधानमन्त्रिणा नरेन्द्र मोदिना द्विदलानाम् उत्पादनं समेधितुं नैके पदक्षेपाः विहिताः। अपि च श्रीशाहेन उक्तं यत् प्रशासनं समेभ्यः पञ्जीकृत कृषकेभ्यः न्यूनतम समर्थन मूल्ये द्विदलानां क्रयणं करिष्यति। यतो हि कुपोषणं वारयितुं द्विदलानां महत्वपूर्णा भूमिका वर्तते। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य हंसराज रघुवंशी द्वारा गीतं रामभक्तिपरं गीतं
सामाजिकसञ्चारपटले उपस्थापयत्। प्रधानमन्त्रिणा उक्तं यत् सम्पूर्णं राष्ट्रं भगवतः श्रीरामस्य अयोध्यायां स्वागताय हर्षपूरितं वर्तते। अपि च प्रधानमन्त्री अवोचत् यत् भक्ताः निजभावान् प्रकटयन्ति, आनन्दं च अनुभवन्ति। तेन जनाः अपि भक्तिगीतश्रवणाय अध्यर्थिताः। दिल्ल्याः उपराज्यपालेन वी.के. सक्सेना इत्यनेन दिल्ली सर्वकारस्य अधिकारिद्वयं विरुध्य सीबीआई इत्यनेन निरीक्षणस्य आदेशः प्रदत्तः। उभयोः अधिकारिणोः उपरि 23,200 कोटिरूप्यकाणां कथित भ्रष्टाचारस्य आरोपः वर्तते। उभौ अधिकारिणौ वन्यजीव विभागे आस्ताम्। आरोपमस्ति यत् उभौ कूटपत्रस्य आधारेण विभागस्य कोषात् 23,200 रूप्यकाणां हस्तान्तरणम् अन्यस्मिन् संरक्षणकूटवित्तकोषेषु कृतवन्तौ। सक्सेनया अस्य प्रकरणस्य निरीक्षणं भ्रष्टाचारनिरोधविध्यन्तर्गतं कारयितुं सीबीआई इत्यस्य प्रस्तावः स्वीकृतः। रक्षामन्त्रालयेन अद्य राजधान्यां नवदिल्ल्यां 2,800 कोटिरूप्यकाणां रक्षोपकरणानि क्रेतुं सन्धिद्वयं हस्ताक्षरैः प्रमाणितम्। इमे सन्धिद्वयं जुपिटर वैगन्स लिमिटेड अथ भारत अर्थ मूवर्स लिमिटेड समवायाभ्यां सह कृतम्। रक्षामन्त्रालयेन उक्तं यत् प्रशासनेतर समवायाभ्यां रक्षोपकरणानां क्रयेण रक्षाक्षेत्रे आत्मनिर्भर भारतस्य दृष्टिकोणं दृढीभवति। अस्मिन् रविवासरे बांग्लादेशे राष्ट्रियनिर्वाचनं भविष्यति। 300 आसनानां कृते 70,900 अभ्यर्थिनां भागस्य निर्णयं प्रायः 39,100 यावत् मतदातारः करिष्यन्ति। सत्तारूढः आवामी लीग इति दलं चतुर्थं कार्यकालं प्राप्तुं 6,200 आसनेषु प्रतिस्पर्धां कुर्वन् अस्ति। शेख हसीनायाः नेतृत्वे आवामी लीग इति दलं नवोत्तर-2000 सत्तायां विद्यते। संसदि मुख्यविपक्षिदलेन जटिया पार्टी इत्यनेन 65,200 प्रत्याशिनां नामाङ्कनं निर्वाचनाय कृतम् अस्ति। देशस्य 20 राज्यानां केन्द्रशासितप्रदेशानां च 1200 क्रीडकाः अद्य दीव इत्यत्र प्रथम बहुस्पर्धा आयोजने सहभागं कुर्वन्ति। एतत् आयोजनं प्रथमवारं भविष्यति। दीवस्य घोटला तटे क्रीडकाः 8 क्रीडासु प्रतिभागं करिष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी आभाषीयमाध्यमेन प्रतिभागिनः सम्बोधयिष्यति। युवकार्यक्रम क्रीडामन्त्री अनुराग सिंह ठाकुरः आयोजनस्य मुख्यातिथिः भविष्यति। भारत दक्षिण अफ्रीका दलयोः मध्ये क्रीडितायाः क्रिकेट शृङ्खलायाः द्वितीया अन्तिमा स्पर्धा भारतेन विजिता। स्पर्धायाः द्वितीये दिने द्वितीये पर्याये भारतेन 69 धावनाङ्कानां लक्ष्यं सारल्येन प्राप्तम्। इतः पूर्वं शृङ्खलायाः प्रथमा स्पर्धा दक्षिण अफ्रीका दलेन विजितासीत्। द्वितीयस्पर्धायां श्रेष्ठप्रदर्शनाय भारतस्य मोहम्मद सिराजः स्पर्धापुरुषः प्रचितः। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी शनिवासरे जयपुरस्य राजस्थान अन्ताराष्ट्रियकेन्द्रे आरक्षि महानिदेशकानां महानिरीक्षकाणां च 23,200 अखिल भारतीय सम्मेलने भागं भजिष्यति। भारत नेपाल देशाभ्यां विद्युत् क्षेत्रे निवेश क्षेत्रे च महत्वपूर्ण सन्धिद्वये हस्ताक्षराणि कृतानि। केन्द्रीय सहकारिता मन्त्री अमित शाह अवोचत् यत् भारतं 27,200 वर्षं यावत् द्विदलक्षेत्रे आत्मनिर्भरं भविष्यति। अपि च भारत दक्षिण अफ्रीका दलयोः क्रिकेट शृङ्खलायाः द्वितीया अन्तिमा स्पर्धा भारतेन विजिता। इति वार्ताः।